ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ आतून इन्द्रक्षुमन्तं चित्रं ग्राभं सङ्गृभाय महाहस्ति दक्षिणेन विद्माहित्वा आतु विकूर्मिं तु विदेष्णं तु विमघं तु विमात्रमवोभिः न हित्वा आशूरदेवानमर्ता आसोदित्सन्तं भीमन्नगां वारयन्ते एतोन्विन्द्रं स्तवामेशानं वस्वस्वराजं न राधसामर्धिषन्नः प्रस्तोषदुपगासि शच्छ्रवत्सामगीयमानम् अभिराधसा जुगुरत आनो भरदक्षिणेनाभिसव्येन प्रमृश इन्द्रमानो वसोर्निर्भाक उपक्रमस्वाभरधृषदा धृष्णो जनानाम् अदा आशोष्टरस्य वेदाः इन्द्रय उनुते अस्ति वाजो विप्रेभिः सनित्वः अस्माभिः सुतं सनुहि सद्यो जुवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वशैश्च मक्षूजरन्ते निषुसीद गणपते गणेषु त्वामाहुर्विप्रथमं कवीनां न ऋते त्वत्क्रियते किञ्चनारे महामर्कं मघवञ्चित्रमर्च अभिख्यानो मघवन्नाधमानान् सखे बोधुवसुपते सखीनां रणङ्कृधिरणकृत्सत्यशुष्मा भक्ते चिदा भजा राये अस्मान् गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोदिभिः सीदसादनम्।